ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। ततश्च द्वादशे मासे चैत्रे नवमिके तिथौ नक्षत्रे धिदिदैवत्ये सोच्चसंस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पीठौ विन्दुना सह प्रोध्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयद्रामं सर्वलोकनमस्कृतम्. श्रीराम अष्टोत्तर शतनामस्तोत्रम्. श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जैत्रो जिदामित्रो जनार्दनः विश्वामित्रप्रियो दान्त शरणत्राणतत्परः वालिप्रमदनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधर सदा हनुमदाश्रितः कौसलेयघरध्वंसी विराधवद पण्डितः विभीषणपरित्राधा हरकोदण्डखण्डनः सप्ततालप्रवेता च दशग्रीवशिरोहरः जामदग्निमहादर्प दलनस्ताडकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकीर्तनः अहल्याशापशमनः पितर्भक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रक्षवानरसङ्घाति चित्रकूटसमाश्रयः जयन्तत्राणवरद सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवान् जीवन मायामारीजहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदार सुग्रीवेप्सितराजितः सर्वपुण्यादिकबल स्मृतः सर्वाघनाशनः आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्योदयोदयासार पुराणपुरुषोत्तमः स्मितवक्त्रोमितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवाराशि सर्वतीर्थमयो हरिः श्यामाङ्गसुन्दरसूर पीतवासाधनुर्धरः सर्वयज्ञादिपो यज्वा जरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वाभगुणवर्जितः परमात्मा परब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः धाम पराकाशपरात्परः परेशपारगपार सर्वदेवात्मकः परः इति श्री रामोष्टोत्तरशतनामस्तोत्रं समाप्तम्.